सर्वगाढं दुष्टये आत्मकानि प्रदाशानि पशुशानि दोषन्नवयसानि अग्निः प्रजां बहुलां मे करोत्वन्नं पयोरेतो असमाशुधता मां विनिपिदियादिति जगदम्बे निदियादिति Yeah.
पुष्पै देवादिवन्दनम् यो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः शान्तिः मन्त्रपुष्पाञ्जलिः हस्ते पुष्पम् अक्षम् गृहीत्वा तत्र पुष्पाञ्जलिः ॐ जिनेन जनमजयन्तदेवाणि धर्माणि सुमन्या सन्ना ते हनाकम् महिमानः पतञ्जलपूर्वे साध्याः सन्ति देवाः हरिः ॐ विश्वचरुतु पिबतो मुखो पिबतो बाहुरुतु पिबतो पादः शम्बाह्व्यङ्गमधिकम् पर्वेभ्या वा भूमि जयनम् देवैकः हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्।